सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन निर्धनकुलीयः बालकः विद्याभ्यासः कर्तव्यः इति तस्य महती इच्छा, किन्तु दारिद्र्यकारणतः तेन विद्यालयं प्रति गन्तुं न शक्तं। प्रतिदिनं तेन मेषपालनं करणीयं भवति स्म। मेषान् चारणाय नीत्वा तृणचरणे नियोज्यः सः विद्यालयस्य वातायनस्य पार्श्वे तिष्ठति स्म। अध्यापकः यद्यत् पाठयेत् तत्सर्वं श्रद्धया शृणोति स्म च। अथ कदाचित् शिक्षणाधिकारी तं विद्यालयं परिशीलयितुम् आगतवान्। सः छात्रान् उद्दिश्य 5 प्रश्नान् अपृच्छत्, किन्तु कोऽपि छात्रः उत्तरं वक्तुं न शक्तवान्। सर्वे मुखम् अवनमय्य उपविशन्। अध्यापकस्य मुखं विवर्णं जातं। तावता वातायनात् कश्चन स्वरः श्रुतः, श्रीमन्, एतेषां प्रश्नानाम् उत्तराणि अहं वक्तुम् अर्हामि इति। सर्वेषां दृष्टिः वातायनदिशि गता। शिक्षणाधिकारी तं बालकम् अन्तः आनय्य तस्य मुखात् सर्वेषां प्रश्नानाम् उत्तराणि अशृणोत्। ततः तस्य बालस्य परीक्षणाय अन्ये केचन प्रश्नाः तेन पृष्टाः। तेषामपि समुचितम् उत्तरम् उक्तं तेन बालकेन। महाप्रतिभाशाली असि त्वं। तव प्रतिभा मेषपालनादिना व्यर्थता न गच्छेत् इति उक्त्वा सः शिक्षणाधिकारी तेन सह तदीयं गृहं गत्वा मातापितरौ दृष्ट्वा, एतस्य असाधारणी प्रतिभा, एषः विद्याभ्यासं कुर्यात्, तदर्थम् अपेक्षिताम् अर्थव्यवस्थाम् अहं करिष्यामि, विद्यालयं प्रति गमनाय एतस्मै अनुज्ञा देया इति प्रार्थितवान्। मातापितरौ सहर्षम् अनुज्ञां दत्तवन्तौ। तदनन्तरदिनतः सः बालकः विद्यालयं प्रति गमनम् आरब्धवान्। तस्य नाम राधाविनोदपालः इति। अग्रिमे काले सः विधिशास्त्रम् अधीत्य आङ्ग्लशासनकाले भारतीयकरव्यवस्थानिर्माणे विशेषपात्रम् ऊढवान्। द्वितीयजागतिकयुद्धकाले अन्ताराष्ट्रीयन्यायाधीशत्वेन अपि कार्यं कृत्वा तेन जपानीयानाम् आदरपात्रता अपि आसादिता। तस्य नाम राधाविनोदपालः इति। अग्रिमे काले सः विधिशास्त्रम् अधीत्य भारतीयकरव्यवस्थानिर्माणे विशेषपात्रम् ऊढवान्। द्वितीयजागतिकयुद्धकाले अन्ताराष्ट्रीयन्यायाधीशत्वेन अपि कार्यं कृत्वा तेन जपानीयानाम् आदरपात्रता अपि आसादिता।